ఓం నమ శివాయ శ్రీకలహస్తీశ్వరాలయంలో పవిత్రోత్సవాలు ఐదవ రోజు సందర్భంగా ఆలయంలోని పరివార దేవతలకు మాలలు సమర్పించారు ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహే తన్నో రుద్ర ప్రచోదయాతో ఓం अस्ति अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकालानिकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युं जयाय सर्वेश्वराय शिवाय श्रीमन्महादेवाय नमः ॐ त्रयं यजामहे सुगन्धिं पुष्टिवदनं उर्वारुकमिव बन्दनात् मृत्युर्मुक्षीयमामृतात् ॐ ईशानस्सर्ववेद्यानाम् ईश्वरसर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो ॐ नमः शिवाय नमः शिवाय नमः शिवा शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ श्रीकालहस्तेश्वराय नमः ॐ श्रीकालहस्तिश्वराय नमः ॐ श्रीकालहस्तिश्वराय नमः ॐ श्रीकालहस्तिश्वराय नमः ॐ श्रीकाळहस्तीश्वराय नमः ॐ कैलासवासी भगवान् श्रीकलहस्तीस्वरः शिवः करोतु नित्यकल्याणं करुणावर्णालयः ॐ नमः शिव